तस्माच्छादा अजावयः तं जंवर बाहिरके वृक्षं पुरगं जातं मंगलदातेन देवाजंसत्य पुरगश्च येते एते पुरगणपतिवे आगते दाहवेकरण्णः मगमाकिं मासदकिं भागमेरुपादक्षते ब्रह्मणस्यां कमासदभावराजन्यमकृता ओरो तदस्व उदयस्य वत्वा वक्षुद्रो अजायत चन्द्रमा मनसो जातर्जो तर्जो अजायत श्रोत्रादवायुश्च प्राणश्च मुख हदानि विजायदाभ्यमा नाभ्य आसेदं दारिक्यगुणं निर्णोदो समर्थाभ्यां भवेदा श्रोत्रादा लोकात् अकल्पयन्नः यमुर्गणिकादिवायुमेजन्तवसन्तोस्यादे सेदाशङ्कृतं इदमं सरस्वे सप्ताश्चानः परेध स्त्रियां सप्तासमिधा कृतः देव यदिभ्यं तन्मानः अतदेव पुरगम परसमेकेनिकेमयन्तदेवासानो गर्माणि पुण्यन्याददेहागमयमानसन्द्रेतुपदेशाद्यातं देवहादेवस्याहासुमितं कृतव्यवनसायजः विस्कर्माणं तदेव समग्रातकहे तस्याः तत्त्वाशावेद द्रवयते तन्मनं दिव्यांतो माजायमग्रे वेदामेदं भृगन् महान्तमायुक्तं तस्मः रथास्तं तमेवे वेस्वादेन नाभ्यमृतमुक्राभ्रवृतं कर्मयोगतन्त्रः जुजमानस्य बहुधा विजायते तत्तजनपरुतमुक्राभ्रयोगतन्त्रः पूर्वे पूर्वो देवश्चतुमि जातो नमः चोप वैरुचाय प्रमणे रोचहरणं जयन्तो दिव्या अग्रे ततो नमः हरिन्द्रवणं विद्यातस्य देव्या असन्तभ्यो श्रेष्ठते लक्ष्मी स्पत्न्यानावो रात्रोपासवे दक्षत्राणि रूपमन्त्रयो याततमेखानम एखान सर्वलोकानम एखानः ओम अद्य ओम श्री शिवाय नमः देवाय नमः हरे ओम अब ये वाला नामेमो धनानाथो मृदं संग्रद एक विरह सतवंशेन अजयत्तसाग्रद्रय संग्रहन्तमेनानि मे मेक्षतमतिज्ञानो यत् युद्धकारेण दुर्संग्रहणं तदेन्द्रेणं दयतं ततः सहस्राभ्यं मिथो नरायगो तन्निर्णां सहायगो हस्ते सहायगो नीलगङ्ग्रेसभ्यं सहायगं सहस्राश्रुतं सहिता इन्द्रो गणेन हतगुं श्रेष्ठितं सोमवदं भवतमरे प्रतीतारेभ्यः सुदेवरसेन रक्षोधर्मिन्द्रे उपावं मानवः ओम प्रवृतं गुरुनां गुरुतं प्रधाय हवरविन्द्राय सुरेभ्यः ओम गोत्रमिन्द्रकुराणं धरनं सुरं ओम इमं गं सजातो असजात अनुग्रहं तो सखायं अनोता गुरुं गुरुं अविपुत्राणि